येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। यत्पर्यन्तम् अभवत् तद्राजस्य बहुश्रुतेनैवास्त्रियाम्। साल्वेय गान्धारिभ्यां महोदय सर्वम् अभवत्। अस्तु, तद्राजस्य बहुषु तेनैव अस्यां कम्बोजात् लुक् करणीयम् अथवा अभवत् वा? न लुक् करणीयम्। एतत् सूत्रमस्ति खलु? आमां, कम्बोजात् लुक्। अस्तु, तर्हि वदतु। कम्बोजात् लुक् इति अस्ति, तत्र द्विपदं सूत्रम्। कम्बोजात् लुक् इति द्विपदं सूत्रम्। जनपदशब्दात् क्षत्रियात्, जनपदशब्दात् क्षत्रियात् इति अनुवर्तते। जनपदशब्दात् क्षत्रियात् पुनः तद्राजाः इत्यपि अनुवर्तते। तद्राजाः पूर्वसूत्रात् तद्राजाः इति अनुवर्तते। तदनन्तरं तद्राजप्रत्ययस्य लुक् लोपः भवति। तद्राजसंज्ञकप्रत्ययस्य लुक् लोपः भवति। अस्मात् तद्राजस्य लुक् इति सूत्रार्थः। अस्मात् तद्राजस्य लुक्। अस्मात् इत्युक्ते कम्बोजशब्दात् तद्राजस्य लुक् स्यात् इत्यर्थः। लुक् लोपः भवति। कम्बोजस्य अपत्यम् इति अस्ति। कम्बोजस्य अपत्यम् इत्यर्थे किं भवति? कम्बोजशब्दात् किं भवति? एतेन सूत्रेण जनपदशब्दात् क्षत्रियाद् अन्य इति सूत्रेण अन्यप्रत्ययः भवति। कम्बोजशब्दात् जनपदशब्दात् क्षत्रियाद् अन्य इति सूत्रेण अन्यप्रत्ययः भवति। तर्हि तस्य अन्यप्रत्ययस्य तद्राजसंज्ञा तु अस्ति एव। तस्य ते तद्राजाः इति तद्राजसंज्ञा अस्ति। तद्राजसंज्ञा अस्ति इति कृत्वा कम्बोजशब्दात् तद्राजस्य किं भवति? लुक् लोपः भवति। तर्हि कम्बोजानां राजा इत्यर्थे कम्बोजः इत्येव लुक्। कम्बोजानां राजा इति विग्रहम्। कम्बोजानां राजा इत्यर्थे किं भवति? तत्र अन्यप्रत्ययः भवति, परन्तु तस्य अन्यप्रत्ययस्य किं भवति? अन्यप्रत्ययस्य लुक् लोपः भवति। तर्हि कम्बोज इति प्रातिपदिकं भवति। तद्धितरूपमस्ति कम्बोजः। लुक् लोपः भवति इति कृत्वा तद्वदेव भवति कम्बोज। तर्हि कम्बोज इत्यस्य सुप्रत्यये ऋत्वे विसर्गे कम्बोजः इति रूपं भवति। कम्बोजः, कम्बोजौ इति द्विवचनं दर्शितं तत्र कम्बोजौ इति। वार्तिककारः वदति अयं प्रत्ययः तद्राजसंज्ञकप्रत्ययस्य लोपः लुक् लोपः कुत्र न भवति? केवलं कम्बोजादिति न भवति, कम्बोजादिभ्यः इति वक्तव्यम् इति। अर्थात् कम्बोजादिगणः करणीयः इति। अर्थात् तस्य मतम् इतोपि अन्येपि शब्दाः सन्ति तादृशाः एवं लुक् लोपः भवति। केवलं कम्बोजशब्दः इति नास्ति इति। तदर्थमेव तत्र वार्तिकमस्ति किं कम्बोजादिभ्य इति। कम्बोजादिभ्यः जनपदशब्दादिति तत्र लुक् भवति इति तत्र अन्येपि सन्ति इति। यदा उदाहरणाय किं भवति? चोलः,
शकः द्व्यज्लक्षणस्य अणः लुक् केरलः यवनः अणुलुक् कम्बोजाः समरे इति पाठः तु सुगमः इति। तर्हि चोळः शकः इत्युक्ते द्व्यज्लक्षण किं भवति यदा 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 शकः शकानां राजा चोळानां राजा इति उभयत्रापि अण् प्रत्ययः भवति। द्व्यच् लक्षणस्य अण् द्व्यच् लक्षण अण् अर्थात द्व्यज मगध इत्यादि सूत्रं वयं पूर्वं पठितवन्तः। द्व्यज मगध इत्यादि तेन सूत्रेण किं भवति तत्र द्व्यज मगध इत्यादि सूत्रेण तत्र अण् प्रत्ययः भवति। तस्य चोळानां राजा चोळः शकानां राजा शकः। तर्हि चोळ शब्दात् अण् प्रत्ययः भवति। तस्य अण् प्रत्ययस्य तद्राजसंज्ञा अस्ति। तर्हि तद्राजसंज्ञकस्य तस्य प्रत्ययस्य किं भवति कम्बोजादिभ्य इति वक्तव्यम् इति वार्तिकेन लुक्लोपः भवति। कम्बोजादिभ्य इति केवलं कम्बोजाद् लुक् न कम्बोजादिभ्यः लुक् इति वक्तव्यम् इति आशयः। तर्हि कम्बोजादिभ्यः लुक् इति करणीयम् इति। तर्हि चोळशब्दात् किं भवति तस्य अण् प्रत्ययस्य लुक्लोपः चोळ चोळः शक शकः उभयत्रापि द्व्यज्लक्षणस्य अणः लुक्। पुनः केरलः यवनः उभयत्रापि अन्य जनपदशब्दात् क्षत्रियाद् अन्य इति अन्यप्रत्ययः। केरलानां राजा केरलः यवनानां राजा यवनः उभयत्रापि एवं भवति। अन्यप्रत्ययः भवति। अन्यप्रत्ययस्य तद्राजसंज्ञा अस्ति इति कृत्वा तत्र किं भवति तत्र लुक्लोपः भवति। तर्हि केरलः यवनः इति। तदनन्तरं किमस्ति द्व्यञ् मगध कलिङ्ग सूरमसाद् अण् तदभूत्। पुनः किमस्ति केरलः इति कम्बोजाः समरे इति पाठः सुगमः इति दृश्यते तत्र। कम्बोजाः सग दीर्घपाठे तु कम्बोजो अभिजनो येषाम् इत्यर्थः। कुत्रचित् काम्बोजाः इत्यपि प्रयोगः दृश्यते। काम्बोजाः इत्यपि अस्ति। एकनिमेषः। चोळशकौ देशविशेषौ राजविशेषौ च केरल इति केरल यवन शब्दौ देशराज उभयवाचिनौ अणुलुक् इति जनशब्दादिति ननु कम्बोज इति कथम् इति काम्बोज इति कथं लुक् प्रसङ्गादित्यतः कम्बोजाः समरे इति। तत्र प्रश्नः कुत्रचित् काम्बोज इति प्रयोगः दृश्यते। काम्बोजः इति कुत्रचित् प्रयोगः दृश्यते। दीर्घान्तशब्दस्य प्रयोगः दृश्यते। रघुवंशे कम्बोजाः सुगमे इत्यपि पाठः अस्ति। काम्बोजाः समरे इत्यपि पाठः अस्ति। कम्बोजाः समरे इत्यपि अस्ति काम्बोजाः समरे इत्यपि अस्ति। तर्हि कथं काम्बोजाः इति प्रयोगः आगतः इति प्रश्नः। तस्य उत्तरमुक्तं कम्बोजाः समरे इति पाठः सुगमः अर्थात् तदेव योग्यमस्ति। किं कम्बोजाः समरे इति अस्ति। यत्र दीर्घपाठः भवति तत् कथमिति चेत् तत्र दीर्घपाठे तु कम्बोजः अभिजनो येषाम् इत्यर्थः। तत्र भिन्नविग्रहवाक्यं दर्शयति। कम्बोजः अभिजनः इति कम्बोजाः इति पाठः अस्ति। तस्य समीचीनतां दर्शयितुम् आचार्यः उपायं वदति। तत्र प्रथमान्त कम्बोज शब्दः तस्मात् अभिजनः इत्यर्थे
अण् प्रत्ययः आगतः। तदर्थं सूत्रमपि तत्र दत्तं किं सिन्धुतक्षशिलादिभ्यो अणञौ इति सूत्रम्। तत्र सिन्धुतक्षशिला आदि तत्र आदिग्रहणेन अन्येषामपि तर्हि सिन्धुतक्षशिलादिभ्यः अणञौ इति अस्ति। अणञौ इति अस्ति। तेन तस्मात् किं भवति अर्थात् अभिजनशब्दः यत्र पूर्वैः उषितं सः अभिजनः इति अग्रे वक्ष्यति। एतस्य सूत्रस्य विवरणं यदा भवति तदा एतस्मिन् विषये विवरणम् अग्रे दीयेत इति मनोरमा तत्र मनोरमायाम् उक्तं तथा वयं पश्यामः। तत्र अचां मध्ये आदेः अचः दीर्घभूतस्य पाठेतु इत्यर्थः। इत्युक्ते दीर्घपाठे इत्युक्ते दीर्घपाठे इत्युक्ते अचां मध्ये आदेः अचः दीर्घभूतस्य पाठे इत्युक्ते काम्बोजः इति पाठे। अचां मध्ये आदि इत्युक्ते काम्बोजः इत्यत्र अभिजन इति यत्र पूर्वम् उषितं सः अभिजनः इत्यग्रे वक्ष्यति। तदा वयं पश्यामः सिन्ध्वादौ कम्बोजशब्दस्य पाठः अस्ति। सिन्धुतक्षशिला इत्यादि गणे किमस्ति कम्बोजशब्दस्य उल्लेखः अस्ति। तेन कारणेन तत्र किं भवति तत्र अण् प्रत्ययः भूत्वा काम्बोजाः अभिजनः इत्यर्थे काम्बोजाः इति प्रयोगः इति कथंचित् आचार्यः तत्र तस्य समन्वयं करोति। परन्तु कम्बोजाः समरे इति पाठः सुगमः इत्यपि आचार्येण तत्र प्रतिपादितम्। तर्हि अग्रे गच्छामः। तावदेव अस्ति तत्र विवरणं सिन्धुतक्षशिलादिभ्यो अणञौ इति अण। स्त्रियाम् अवन्ति कुन्ति कुरुभ्यश्च इति अग्रिमं सूत्रम्। तद्राजस्य लुक् स्यात्। किं किमस्ति तत्र स्त्रियां जनरली लुक् लोपः तत्र स्त्रियाम् इति भवति। स्त्रियाम् अवन्ति कुन्ति कुरुभ्यः च इति त्रिपदं सूत्रम्। स्त्रियाम् अवन्ति कुन्ति कुरुभ्यः च इति त्रिपदं सूत्रम्। लुक् इति अनुवर्तते। जनपदशब्दात् क्षत्रियाद् अनुवर्तते। तद्राजाः इति अनुवर्तते। प्रत्ययः इति अनुवर्तते। किं किमस्ति लुक् अनुवर्तते। जनपदशब्दात् क्षत्रियाद् इति अनुवर्तते। तत्र स्त्रियामिति तत्र सूत्रार्थं पश्यामः वयं। तत्र किमस्ति तद्राजस्य लुक् स्यात् इति अवशिष्टम् उक्तमस्ति। पूर्वविवरणम् अस्माभिः करणीयम्। इत्युक्ते तत्र किं भवति क्षत्रिय अभिधायी जनपदवाची क्षत्रियवाची जनपदशब्दाद् अवन्ति कुन्ति तथा कुरु एतेषां त्रयाणां शब्दानां परवर्ती तद्राजप्रत्ययस्य स्त्रीलिङ्गविवक्षायां लुक् लोपः स्यात्। स्त्रीलिङ्गविवक्षायां लुक् लोपः स्यात्। तत्र किम् अभवत् पश्यतु एकवारमपि के शब्दाः अवन्ति कुन्ति कुरु एतेषां त्रयाणां शब्दानां एतेभ्यः कुरु यदा प्रवर्ति तद्राजप्रत्ययस्य स्त्रीलिङ्गविवक्षायां लुक् लोपः भवति इति तद्राजस्य लुक् स्यात् इति। तत्र कथमस्ति अवन्ति इति अस्ति। अवन्ति जनपदस्य राजकुमारी अवन्तेः अपत्यं स्त्री। अवन्तेः अपत्यं स्त्री इत्यर्थे अवन्ति इति
ह्रस्व अकारान्त शब्दः वृद्धेत् कोसलाजादा ञङ् इति सूत्रेण तत्र ञङ् प्रत्ययः भवति ञङ् प्रत्ययः भवितुम् अर्हति तर्हि अवन्ति य इति भवति अवन्ति य ञित्तस्ति ञित्तस्ति ञङ् तर्हि अवन्ति य तस्य किं भवति तद् तद्राजसंज्ञकमस्ति ञङ् तद्राजसंज्ञकमस्ति ञङ् तद्राजसंज्ञकमस्ति इति कृत्वा अनेन सूत्रेण क्रियामवन्ति कुन्ति कुरुभ्यश्च इति सूत्रेण तस्य ञङ् प्रत्ययस्य लुक् लोपः भवति तत्र पुनः ङीष् प्रत्ययः भवति इतो मनुष्यजातेः इति इतो मनुष्यजातेः इति ङीष् प्रत्ययः तर्हि किं भवति अवन्ति ङीष् अवन्ति इ अवन्ति इ इति भवति इकारलोपः अनन्तरम् अवन्ति इति भवति अवन्ति इ यस्य च इति इकारलोपः भवति अवन्त इ अवन्ति इति सुप्रत्ययस्य लोपे अवन्ति इति रूपं भवति तदनन्तरम् अग्रे अग्रिमं किमस्ति उदाहरणं कुन्ती इति कुन्ती कुन्ती इत्यत्रापि एवमेव अस्ति कुन्तेः अपत्यं स्त्री कुन्तेः अपत्यं स्त्री कुन्तेः अपत्यं स्त्री इत्यर्थे कुन्तेः अपत्यं स्त्री इत्यर्थे कुन्ती शब्दः एवमेवं प्रक्रिया सेम् समानमस्ति सेम् तत्र समानमस्ति ञङ् प्रत्ययः एतत् सर्वं समानं कुरु कुरोः अपत्यं स्त्री कुरुनादिभ्यः इति सूत्रेण ञ प्रत्ययः भवितुमर्हति कुरु शब्दात् कुरोः अपत्यम् इत्यर्थे ञ प्रत्ययः ञ प्रत्ययस्यापि तद्राजसंज्ञा अस्ति तद्राजसंज्ञा अस्ति इति कृत्वा तत्र किं भवति तस्मात् पुनः तस्य लुक्लोपः तत्र ऊङ्मुतः इति सूत्रमस्ति ऊङ्मुतः इति स्त्रीप्रत्ययविधायकं सूत्रम् ऊङ् इति प्रत्ययः भवति ऊङ् प्रत्ययः भूत्वा किं रूपं भवति कुरुः इति रूपं भवति कुरुः कुरुः इति स्त्रीलिङ्गशब्दः कुरोः अपत्यम् इति कुरुः ऊङ्मुतः इति सूत्रं स्मरतु स्त्रीप्रत्ययप्रकरणे ऊङ् प्रत्ययविधायकं सूत्रम् तस्य पुनः विभक्तिकार्याणि भूत्वा कुरुः इति रूपं भवति अग्रिमं सूत्रम् अतश्च अतश्च अतः च इति द्विपदं सूत्रम् अतः च इति द्विपदं सूत्रं स्त्रियाम् इति अनुवर्तते जनपदशब्दात् क्षत्रियात् इति अनुवर्तते लुक् इति अनुवर्तते तद्राजाः इति अनुवर्तते प्रत्ययः इति अनुवर्तते किं किमस्ति स्त्रियां जनपदशब्दात् क्षत्रियात् लुक् तद्राजाः तर्हि सूत्रार्थः किं भवति अत इति तद्राद विशेषणं तद्राजात् तद्राजात् तद्राजात्मकस्य अकारस्य इति अर्थः इति मनोरमा तद्राजात्मकस्य अकारस्य
तस्य तद्राजस्य अकारस्य इति अत इति तद्राजविशेषणम् तद्राजात्मकस्य अकारस्य इत्यर्थः। तर्हि तत्र कथं भवति पश्यामः। वयं सूत्रार्थं पुनरेकवारं पश्यामः। किं भवति सूत्रार्थः तु एवं भवति। स्त्रीत्व विवक्षायां तद्राजसंज्ञकस्य अकाररूपप्रत्ययस्य किं भवति लुक् लोपः भवति। स्त्रीत्व अभिधेये तद्राजसंज्ञकस्य अकाररूपस्य प्रत्ययस्य अकारस्य इति तद्राजस्य अकारस्य स्त्रियां लुक् स्यात् इति। उदाहरणं शूरसेनी इति उदाहरणं। शूरसेनी शूरसेनानाम् अपत्यं स्त्री इति शूरसेनी शूरसेनानाम् किमस्ति अपत्यं स्त्री शूरसेन शब्दः किं भवति जनपद शब्दात् क्षत्रियात् अन्य इति अन्य प्रत्ययः भवति तत्र। तर्हि शूरसेन अन्य इति भवति। तस्य अन्य प्रत्ययस्य तद्राजसंज्ञा तस्य अन्य प्रत्ययस्य अकारः अस्ति। तर्हि पश्यतु इदानीं तत्र तद्राजसंज्ञा अस्ति अकारः अस्ति। तर्हि तद्राजस्य अकारस्य किं भवति लुक् लोपः भवति। तर्हि शूरसेन इति तिष्ठति लुक् लोपः भवति। तत्र जातिवाचकत्वात् किं भवति तत्र ङीष् प्रत्ययः भवति। जातेरस्त्रीविषयादयोपधात् इति सूत्रम्। जातेरस्त्रीविषयाद् अयोपधात् इति सूत्रेण तत्र भवति ङीष् प्रत्ययः भवति। तत्र प्रत्ययलक्षणम् आश्रित्य भवति। अनन्तरं तत्र अपत्यप्रत्ययान्तशब्दः अस्ति खलु एषः अपत्यप्रत्ययान्तशब्दः अस्ति। तर्हि एकः विषयः अस्ति अत्र। यदि लुक् लोपः भवति चेत् प्रत्ययलोपे प्रत्ययलक्षणं भवति वा न लुमदाङ्कस्य इति अस्ति खलु। न लुमदाङ्कस्य इति नियमः। न लुमदाङ्कस्य इति नियमः लुमान् यद् भवति अर्थात् लुक् श्लु लुप् एतेषु प्रत्ययेषु एवं एतेषां नाम्ना यदा तत्र लुक् लोपः भवति चेत् तत्र प्रत्ययलोपे प्रत्ययलक्षणं नास्ति इति अस्ति। तत्र लुक् लोपः अस्ति ञ् इत्यस्य अञ् इत्यस्य लुक् लोपः अस्ति चेत् कथं भवति इति प्रश्नः अस्ति। तस्य उत्तरमस्ति मनोरमायां। पश्यतु मनोरमायां तस्य उत्तरं दत्तं। किम् उत्तरं दत्तम् इति पश्यतु। अञः लुकि प्रत्ययलक्षणम् आश्रित्य अपत्यप्रत्ययान्तत्वेन जातित्वात् ङीष् इति उक्तम्। अर्थात् तत्र संशयः नास्ति। जातेरस्त्रीविषयाद् अयोपधात् इत्येव तत्र ङीष् अस्ति। प्रश्नः न लुमता इति निषेधः भवति खलु इति। तर्हि आचार्यः वदति न लुमता इति निषेधस्तु न। तत् किमर्थं न? ङीष्विधेः अङ्गकार्यत्व अभावात्। तत्र अङ्गकार्यत्वं नास्ति ङीष्विधि। तत्र अन्यत्र सर्वत्र प्रत्ययलोपे प्रत्ययलक्षणम् इति यत्र भवति तत्र अङ्गमाश्रित्य भवति। अङ्गाधिकारे भवति। अत्र तु किं भवति ङीष्विधेः अङ्गकार्यत्वं नास्ति। तत् कृत्वा अत्र लुक् न लुमदाङ्कस्य इत्यस्य प्रवृत्ति अत्र न भवति इत्यर्थः। ङीष्विधेः तत्र संज्ञाश्रितं नास्ति। अङ्गसंज्ञाश्रितविषयः नास्ति। तर्हि लोपः जातः इति कृत्वा तत्र आदिवृद्धिः नास्ति।
आदिवृत्तिः नास्ति। तेन कारणेन किं रूपं भवति? शूरसेनी इत्येव रूपं भवति। शौरसेनी इति न भवति। शौरसेनी इति न भवति। किमर्थं? प्रत्ययस्य लोपः जातः। तेन तत्र किं नास्ति? शूरसेनी इति। अपरं तु मद्री इति अस्ति। मद्री मद्री इति किमस्ति? मद्री मद्राणाम् अपत्यं स्त्री। मद्राणाम् अपत्यं स्त्री मद्री। तत्रापि समानमेव। अणोद्व्यचः इति सूत्रेण तत्र अण् प्रत्ययः भवति। अणोद्व्यचः इति सूत्रेण किं भवति? मद्राणाम् अपत्यं स्त्री इत्यर्थे किं भवति? मद्राणाम् अपत्यं स्त्री इत्यर्थे अण् प्रत्ययः भवति। तस्य अण् प्रत्ययस्य लुक् लोपः भवति। तर्हि मद्राङीप मद्री मद्रङीष् मद्री इति भवति। कथं माद्रीसुतौ इति प्रयोगः इति? तर्हि मद्री इति अस्ति खलु, तर्हि महाभारते कुत्रचित् माद्रीसुतौ इति प्रयोगः दृश्यते। नकुलसहदेवौ इत्यर्थे माद्रीसुतौ इति प्रयोगः तत्र दृश्यते। माद्रीसुतौ पुष्पफले समृद्धे इति। तत्र किमस्ति इत्युक्ते तद् कथं प्रयोगः आगतः? माद्रीसुतौ इति करणीयं खलु, कथं माद्रीसुतः इति प्रयोगः योग्यः वा इति प्रश्नः। ह्रस्वः एव पाठः इति हरदत्तः। अर्थात् हरदत्तस्य मतं पदमञ्जरीकारः, पदमञ्जरीकारस्य मतं किमस्ति? सः वदति माद्रीसुतौ इति प्रयोगः एव प्रामाणिकः, तदेव योग्यम् इति पदमञ्जरीकारस्य हरदत्तस्य मतं। भर्गादित्वं वा कल्प्यम् इति अपरः पाठः। किमस्ति? वेदान्तवादी तत्र भर्गादि एकगणस्य कल्पनां कृत्वा, भर्गादिगणस्य कल्पनां कृत्वा तत्र पुनः तत्र भर्गादिगणस्य कल्पनां करोति। तदनन्तरम् अण् प्रत्ययः भवति। अण् प्रत्ययं कृत्वा तस्य अणः निषेधः कृत्वा तथा एवं कल्पनां कृत्वा वयं माद्री इति शब्दस्य एतत् कर्तुं शक्नुमः इत्यपि इति एकः पक्षः। तदेव भर्गादित्वं वा कल्प्यम् इति। तत्र भर्गादिगणः, भर्गादिगणः इति कल्पना। भर्गादिगणस्य कल्पनां कृत्वा भर्गादिभ्यः अण् प्रत्ययं कृत्वा तस्य आधारेण, तर्हि भर्गादिगणे यदि अयं शब्दः भवति चेत् अयं किं न भवति? तद्राजस्यकारस्य पुनः तत्र लुक्लोपनिषेधं कृत्वा तत्र किं करणीयं? माद्री इति रूपः कल्पनीयः इति कल्प्यम् इति मनोरमा सिद्धान्तकौमुदीकारस्य मतम्। अर्थात् कल्पयितुं शक्यते माद्री इति रूपम् इति। परन्तु हरतः पदमञ्जरीकारः न अनुकूलयति तत्। सः वदति तत्र ह्रस्वः एव पाठः योग्यः इति पक्षद्वयम्। अस्तु।